श्री रामभुजङ्गाष्टकम्। भजे विशेषसुन्दरं समस्तपापकण्टनं स्वभक्तचित्तरञ्जनं सदैव राममद्वयं सदैव राममद्वयं सदैव राममद्वयं जडाकलाभशोभितं समस्तपापनाशकं स्वभक्तवीधिभञ्जनं भजेह राममद्वयं भजेह राममद्वयं भजेह राममद्वयं निजस्वरूपबोधकं कृपाकरं भवावहं शमं शिवं निरञ्जनं भजेह राममद्वयं भजेह राममद्वयं भजेह राममद्वयं सह प्रपञ्चकल्पितं ह्यनामरूपवास्तवं निराकृतिं निरामयं भजेह राममद्वयं भजेह राममद्वयं भजेह राममद्वयं निष्प्रपञ्चनिर्विकल्पनिर्मलं निरामयं श्रीदेहरूपसन्ततं भजेह राममद्वयं भजेह राममद्वयं भजेह राममद्वयं भवाब्धिबोधरूपहं ह्यशेषदेहकल्पितं गुणाकरं कृपाकरं भजेह राममद्वयं भजेह राममद्वयं भजेह राममद्वयं महाशुवाक्यबोधकै विराजमानवाक्पदै परब्रह्मव्यापकं भजेह राममद्वयं भजेह राममद्वयं भजेह राममद्वयं शिवप्रदं सुखप्रदं भवच्चितं प्रमावहं विराजमानदेशिकं भजेह राममद्वयं भजेह राममद्वयं भजेह राममद्वयम्। रामाष्टकमितं पठति यः सुकरं सुपुण्यं व्यासेन भाषितमितं शृणुते मनुष्य विद्यां श्रियं विपुलसौख्यमनन्तकीर्तिं सम्प्राप्य देहविलये लभते मोक्षम्। इति श्री रामभुजङ्गाष्टकं सम्पूर्णम्।